ॐ ब्रह्म मे तु मां मधु मे तु मां ब्रह्ममेव मधु मे तु मां यास्ते सोम प्रजावत्सोऽभिसो अहं दुःस्वप्नहं दुरुष्यः यास्ते सोम प्राणागस्ताञ्जुहोमि त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ते ये ब्राह्मणास्त्रिसुपर्णं पठन्ते ते सोमं प्राप्नुवन्ते आसहस्रात् पङ्क्तिं पुनन्ते। ॐ ब्रह्म मेधया मधु मेधया ब्रह्ममेव मधु मेधया अद्यानो देव सविदः प्रजावत्सवे सौभगम् परा दुःस्वप्निजगुं सुव विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्म आसुव मधुवातार्तायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिभगं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः। य इमं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ते ये ब्राह्मणास्त्रिसुपर्णं पठन्ते ते सोमं प्राप्नुवन्ते आसहस्रात् पङ्क्तिं पुनन्ति। ॐ ब्रह्म मेधवा मधु मेधवा ब्रह्ममेव मधु मेधवा ब्रह्मा देवानां पदवेः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनाग्रध्राणागस्वधितिर्वनानागं सोमः पवित्रमत्येतिरेभन्ने अगंसश्चषद्वसुरन्तरिक्ष सद्धोता वेदिष दतथर्दुरोणसते दृषद्वरसद्रुतसद्व्योमसदब्जा गोजा रतज अद्रिजा रतं बृहते ऋचेत्वा रुचेत्वा समेत्स्रवन्ते सरितो नधेनाः अन्तर्हृता मनसा पूयमानाः घृतस्य धारा अभिचाकशीमे हिरण्ययो वेतसो मध्य आस तस्मां सुपर्णो मधु कृत्कुलाये भजन्नास्ते मधु देवताभ्यः तस्यासते हरयः सप्ततीरे स्वधां दुहाना अमृतस्य धारा य इदं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ते ये ब्राह्मणास्त्रिसुपर्णं पठन्ते ते सोमं प्राप्नुवन्ते आसहस्रात् पङ्क्तिं पुनन्ति। ॐ।